अपि स्वर्णमयी लंका अपि स्वर्णमयी स्वर्णमयी लङ्का लङ्का न मे लक्ष्मण रोचते। न न मे मे लक्ष्मण लक्ष्मण रोचते। रोचते। जननी जन्मभूमिश्च जननी जननी जन्मभूमिश्च जन्मभूमिश्च स्वर्गादपि गरीयसी। स्वर्गादपि स्वर्गादपि गरीयसी। गरीयसी। अपि इति पदम् अव्ययपदम्। स्वर्णमयी स्वर्णमयी इति ईकारान्तः। ईकारान्त शब्द स्वर्णमयी लंका न मे लक्ष्मण। लक्ष्मण इति संबोधन प्रथमा विभक्ति एकवचन लक्ष्मण। रोचते रोचते प्रथम पुरुष एकवचन लट्लकार। जननी जन्मभूमि जन्मभूमि प्लस च जन्मभूमिश्च ष्टुत्वसन्धि जन्मभूमिश्च स्वर्गादपि स्वर्गात् प्लस अपि स्वर्गादपि जश्च संधिं कृत्वा स्वर्गादपि स्वर्गादिति पंचमी विभक्ति एकवचन रूपं करीयसी स्वर्गादपि। अतः पदच्छेदं कृत्वा अपि इति अव्ययं पदं स्वर्णमयी इति ईकारान्त स्त्रीलिंग शब्दः। यथा नदी शब्दस्य रूपाणि तद्वत् स्वर्णमयी स्वर्णमय्यौ स्वर्णमय्यः इति रूपम्। स्वर्णमयी इति प्रथमा विभक्ति एकवचन रूपं लंका आकारान्तः स्त्रीलिंगः रमा शब्दवत्। यथा रमा रमे रमः तद्वत् लंका लंके लंकाः इति रूपाणि तदपि प्रथमा विभक्ति एकवचन रूपं लंका। लंका इति पदस्य विशेषणरूपेण वर्तते स्वर्णमयी। लंका इति स्त्रीलिंगः स्त्रीलिंगशब्दः अतः स्वर्णमयी अपि स्त्रीलिंगशब्दः विशेषणं विशेषणत्वात् विशेषानुसारं लिंगं तथा वचनं भवति विभक्तिश्च। न न इति तदपि अव्ययं पदं न मे मे इत्युक्ते मम मे मे इति चतुर्थी विभक्ति मे मह्यं मे चतुर्थी विभक्ति एकवचनम् अस्मत् शब्दस्य चतुर्थी विभक्ति एकवचन रूपं लक्ष्मण हे लक्ष्मण इति संबोधन। कारान्त पुल्लिंग शब्दः राम शब्दवत् हे राम तद्वत् हे लक्ष्मण। रोचते रुच् धातोः लट्लकार रूपं प्रथमा विभक्ति एकवचनं प्रथम पुरुष एकवचनं रोचते रोचेते रोचन्ते रोचते। जननी नदी शब्दवत् प्रथमा विभक्ति एकवचन रूपं नदी नद्यो नद्यः यथा नदी शब्दः तद्वत् जननी जनन्यो जनन्यः। जननी तद्वत् जन्मभूमिः भूमि इकारान्त शब्दः जन्मभूमिः जन्मभूमिः यस्मिन् भूमौ अस्माकं जन्म अभवत् तस्याः तदेव जन्मभूमिः। जन्मभूमिः च च च इति तदपि अव्ययं पदं स्वर्गात् स्वर्गशब्दस्य पंचमी विभक्ति एकवचन रूपं रामशब्दवत् यथा रामात् इति पंचमी विभक्ति एकवचन रूपं तद्वत् स्वर्गात् इति स्वर्गात् प्लस अपि अपि अव्ययं पदं गरीयसी स्वर्गादपि गरीयसी गरीयसी अपि नदी शब्दवत् प्रथमा विभक्ति एकवचन रूपं गरीयसी गरीयस्यौ गरीयस्यः गरीयसी स्वर्गादपि गरीयसी। किमर्थं गरीयसी स्त्रीलिंगशब्दः जननी तथा जन्मभूमिः एतौ शब्दौ
श्रीलिङ्गे वर्तते अतः एव स्वद्गरीयसी तदपि श्रीलिङ्गे वर्तते अतः अन्वयम् अन्वयः एतावत् भवति हे लक्ष्मण संबोधन हे लक्ष्मण स्वर्णमयी लंका मे न रोचते जननी जन्मभूमिः च स्वर्गादपि गरीयसी हे लक्ष्मण लंका स्वर्णमयी भवति चेदपि न रोचते न अहं न इच्छामि किमर्थम् अहं न इच्छामि जननी जन्मभूमिः च स्वर्गादपि गरीयसी श्रेष्ठा भवति अतः अहं न इच्छामि मे न रोचते लोके मातृसदृशी कापि नास्ति माता शिशुं प्रसूयते पालयति पोषयति स्वात्मानमिव रक्षति च माता मातरं विना शिशुना अपि जीवितुं न शक्यते अतः मातृसदृशी कापि लोके नास्ति मातुः स्पर्शनं पालनं च शिशुः सदा इच्छति माता विना भीतः भवति जीवितुमपि न शक्यते अतः मातुः अतिप्रियः शिशुः तद्वत् शिशोः अपि माता अतिप्रिया भवति एतत्तु केवलं मनुष्येषु अपि न किन्तु सर्वजन्तूनाम् अनुभवः अतः माता श्रेष्ठा भवति गरीयसी भवति पवित्री भवति माता मातुः इव जन्मभूमिः अपि श्रेष्ठा भवति पवित्री भवति यथा मातृ सह दृढसम्बन्धः अस्ति अच्छेद्य सम्बन्धः अस्ति जन्म आरभ्य मरणपर्यन्तं तथा एव जन्मभूमिं प्रति अपि दृढसम्बन्धः अस्ति अस्माकम् अतः एव सर्वे जन्मभूमिं मातरमिव भावयति वयं भारतीयाः इति वदामः वयं भारतीयाः अस्मिन् देशे भारतदेशे वयं वसामः अतः अत्र एव अस्माकं जन्म अभवत् अतः वयं भारतीयाः अन्ये जनाः अमेरिकीयाः चीनदेशीयाः जापान् देशीयाः इति वदन्ति तद्वत् वयं भारतीयाः इति वदामः भारतीयः भारतदेशः अस्माकं जन्मभूमिः यथा मात्रा सह दृढसम्बन्धः तद्वदपि जन्मभूमिं प्रति दृढसम्बन्धः अस्ति सर्वतीर्थमयी माता सर्वदेवमयः पिता इति अन्यत् सुभाषितमपि अस्ति सर्वतीर्थमयी माता सर्वदेवमयः पिता मातरं पितरं यस्मात् सर्वयत्नेन पूजयेत् इति सुभाषितं माता सर्वतीर्थमयी सर्वतीर्थानां समूहः सर्वाणि तीर्थानि एकस्मिन् स्थाने एव वर्तते मातरी एव वर्तते तद्वत् जन्मभूमिः अपि जन्मभूमिश्च सर्वतीर्थमयी जन्मभूमिः एव सर्वतीर्थमयी सर्वतीर्थानां संगमः जन्मभूमिः अतः अत्र रामेण उक्तम् एतत् वाक्यं सुभाषितरूपेण वर्तते रामः वदति यदि रावणस्य लङ्का स्वर्णमयी भवतु हिरण्मयी भवतु हे लक्ष्मण मम स्वल्पमपि इच्छा नास्ति लङ्कां प्रति मम स्वल्पमपि इच्छा नास्ति न मे रोचते अहं न इच्छामि किमर्थम् इति पृच्छेत् रामः वदति
जननी जन्मभूमिः जननी तथा जन्मभूमिः स्वर्गादपि स्वर्गलोकादपि गरीयसी भवति श्रेष्ठा भवति। मम जन्मभूमिः स्वर्णमयी नास्ति चेदपि सा एव गरीयसी स्वर्गादपि इति तत्र राम रामः मातुः तथा मातृभूमिश्च प्रशंसां करोति। तदेव सुभाषितरूपेण अत्र वर्तते। पुनः एकवारं नटामः। अपि स्वर्णमयी लङ्का न मे लक्ष्मण रोचते जननी जन्मभूमिश्च स्वर्गादपि गरीयसी। कृपया रटतु, प्लीज चैंट। अपि सवर्णमयी लङ्का न मे लक्ष्मण रोचते जननी जन्मभूमिश्च स्वर्गादपि गरीयसी।